प्रिय भक्तों, आज शनिवार है और आज शनिवार का दिन शनिदेव को प्रिय होता है। और आज शनिवार के दिन शनिदेव के मंत्रों का जाप या श्रवण करने पर शनिदेव का आशीर्वाद प्राप्त होता है। और मेरे प्रिय भक्तों, शनिदेव के प्रकोप से बचने के लिए जातक पूजा पाठ कई उपाय टोटके करते हैं, लेकिन शनिवार के दिन शनिदेव के कुछ विशेष मंत्रों के जाप या श्रवण करने मात्र से ही जीवन में सुख शांति समृद्धि आती है। और प्रिय भक्तों, जिस भी भक्त पर शनिदेव की कृपा हो जाती है उसके जीवन से सभी दुख समाप्त हो जाते हैं। और शनिदेव अपने भक्त के साथ अन्याय नहीं होने देते, बशर्ते आपको छल कपट ईर्ष्या द्वेष आदि बुराइयों से दूर रहना चाहिए। शनिदेव की कृपा से आपके जीवन में बुरी शक्तियां दूर रहती है और आपके घर परिवार में सुख शांति और समृद्धि बनी रहती है। और प्रिय भक्तों, शनिदेव की 7.5 और ढैया से भी आपको आराम मिलता है। तो आइए भक्तों, शनिदेव के इस दिव्य मंत्र का श्रवण कर लेते हैं। तो उसके लिए बस आपको इस मंत्र को अपने घर या दुकान पर मोबाइल फोन पर चला देना है। और ध्यान रहे, इस मंत्र को कम से कम 108 बार या पूरा ही सुने। और वीडियो पसंद आए तो वीडियो को लाइक अवश्य करें और हमारे चैनल को सब्सक्राइब भी जरूर से कर लें। और हम आशा करते हैं कि इस मंत्र के प्रभाव से आपको शीघ्र ही लाभ होगा। और आप भी कमेंट में जय शनिदेव की लिखना ना भूलें। और मंत्र इस प्रकार है। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं त्वं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं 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 त्वं नमामि शनैश्चरम्।